देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः पुष्पबाण चापाम् अणिमाधिभिरामृता मयूखैः अहमित्येव विभावये भवानी ध्यायेत् पद्मासनस्ताम् विकसितवदनां पद्मपत्राय साक्षी हे पीतवस्त्रां करकलितलसद्देम पद्माम् वराङ्गी सर्वालङ्कारयुक्तां सततमभयदां भक्तनं राम्भवानी श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम् ॐ ऐं ह्रीं श्री श्रीमात्रे नमः श्रीमाता श्रीमहार मत्सिंहासनेश्वरी चिदग्निकुण्ड देवकार्यसमुद्यता देवकार्य समुद्यता उद्यद्भानुसहस्राभाचतुर्बाहु समन्विता रागस्वरूप पाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षु को पञ्च पुन्नाग सौगन्धि कलसत्कचा गुरुविन्द मणिश्रेणी कलोटीरमण्डिता अष्टमीचन्द्र विभ्राज दलिकस्थलशोभिता मुखचन्द्रकलं काभमृगनाभिविशेषा वदन स्मर माङ्गल्य गृहतोरण चिल्लिका वक्रलक्ष्मी परिवाह चलन्मि पुष्पाभनासा दण्ड ताराकांति ताराकान्ति तिरस्कारि नासा भरणभासुरा कदम्बमञ्जरी क्लुप्त मनोहरा ताटङ्कयुगली भूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविभ्रुम बिम्ब शुद्ध विद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्वला कर्पूरवीति कामोद समाकर्षिगन्तरा निरसल्लापमाधुर्यभ्रित कच्छस्मितप्रभापूर मज्जत् कामेश मानसा अनाकलित सादृश्य शुभुक श्री विराजिता काम्रीषमाङ्गल्यसूत्र शोभितकन्धरा ङ्गेयूर कमनीय भुजान्विता रत्नग्रैवेय चिन्ता कलोलमुक्ता का फलान्विता कामेश्वर प्रेम रत्न नाभ्यालवाल रोमालि लता फलकुचद्वये रोमलता धारता समुन्नेय मध्यमा स्तनभारदडन् मध्य